श्रीशेषशैलसुनिकेतन दिव्यमूर्ते नारायणाच्युतहरे नलिनायताक्षीलाकटाक्षपरिरक्षित सर्वलोका श्रीवेङ्कटे मम देहि कर दिव्यहस्ता श्रीमत्सुदर्शनसुशोभितदिव्यहस्तारुण्यसागरशरण्यसुपुण्यमूर्ते श्रीवेङ्कटे समम देहि कर वेदान्तवेद्य भव सागरकर्णधारा श्रीपद्मनाभकमलाचितपादपद्मा लोकैकपावनपरात्परपापहरिम् श्रीवेङ्कटे सममदे लक्ष्मीपते निगमलक्षनिजस्वरूपा कामादिदोषपरिहरितभो ददायिम् दैत्यादिमर्दनजनार्दनवासुदेवा श्रीवेङ्कटेशमम देहि करावलम्बम् ताप विभोरबसान्मुरारे संरक्ष माम् करुणया सरसीरुहक्षा मच्छिष्यमप्यनुदिनम् परिरक्ष विष्णो श्रीवेङ्कटेशममदेहि करावलम्बम् श्रीजातरूपनवरत्नलसत् रीटा कस्तूरिकातिलकशोभिललाटदेशाकेन्दुबिम्बवदनाम्बुजवारिजाक्षा श्रीवेङ्कटेशमम देहि करावलम्बम् विलासा, रत्नाड्यहरपरिशोभितकम्बुकण्ठ केयूरत्नसुविभासि दिगन्तराला श्रीवेङ्कटेशम देहि करावलम्बम् दिव्याङ्गदाम् केयूरभूषणसुशोभितदीर्घवाहो नागेन्द्रकङ्कणकरद्वयकामदायिन् श्रीवेङ्कटेशमम देहि करावलम्बम् स्वामि जगद्धरणवारिधि मामुद्धराद्य कृपया करुणापयो दे। लक्ष्मीं च देहि मम धर्म संवृद्धिहेतुम् मम देहि करावलम्बम् दिव्याङ्गरागपरिचर्चितकोमलाङ्गा पीताम्बरा तनो तरुणार्कदीप्ते सत्कां च मम श्रीवेङ्कटेशमम देहि करावलम्बम् रत्नाढ्यदामसुनिबग्धकटिप्रदेशा माणिक्यदर्पणसुसन्निभजानुदेशा जङ्गाद्वयेन परिमोहित सर्वलोका श्रीवेङ्कटेशमम देहि करावलम्बम् लोकैकपावनसरित् त्वत् पादर्शनदिनेशमः प्रसादात् हतम् तमश्च सकलं लयमापभूमन् श्रीवेङ्कटेश मम देहि करावलम्बम् कामादिवैरिनिवहोच्युतमे प्रयातः दारिद्र्यमप्यपगतं सकलं दयालो दीनं क्षमां समवलोक्यदयार्दृष्ट्या मम देहि करावलम्बम् श्रीवेङ्कटेशपदपङ्कजषट्पदेना श्रीमन्नुसिंहयति नारचितं जगत्या एतत् पठन्ति मनुजाः ते प्राप्नुवन्ति परमां पदवीं मुरारहे इति श्रीश्रृङ्गेरिजगद्गुरुणा శ్రీ నృసింహ భారతి న విరచితం శ్రీ కరావలంబ స్తోత్రం సంపూర్ణం ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ను సపోర్ట్ చేయండి